श्री गणेशाय नमः। अस्य श्रीरामरक्षस्तोत्रमन्त्रस्य बुधकौशिकऋषिः अनुष्टुप् छन्दः। श्री सीतारामचन्द्रो देवता सीताशक्तिः। श्रीमद्हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षस्तोत्रजपे विनियोगः। ध्यायेद्याजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढा सीतामुखकमलमिललोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सहसितोन्नतधनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगद्रातो माविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापाग्निं सर्वकामदां शिरो मे राघवः पातु भलं दशरथात्मजः कौसल्ययो दृशो पातु विश्वामित्रप्रियः श्रुतिग्रहणं पातु मुखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्निजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनि हनुमत्प्रभुः ऊरुरघुत्तमः पातु रक्षःकुलविनाशकृत् जाननी सेजकृत पातु जङ्गे दशमुखान्तकः पादौ विभीषणश्रीतः पातु रामोऽखिलं वपुः एतं रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणश्चद्मचारिणः न विरुष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्द्यते जगच्चैत्रकमन्त्रेण रामन्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्ताः सरसिद्धायाः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्यात्राज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यदा स्वप्ने रामरक्षामिमारमहरः ततलिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलपदाम् अभिरामः श्रीलोकानां रामः श्रीमान् सनः प्रभुः तरुणरूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो क्षीरकृष्णजनाम्बरो फलमूलाशनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथसहितो भ्रातरौ रामलक्ष्मणो शरण्यो सरसत्त्वानां श्रेष्ठो सरधनुष्मातां रक्षाकुलनिहन्तरो त्रायेतान् रघुत्तमो अत्तसज्जधनुषा विषस्पृशा वक्ष याशुधनिषङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणाय वघ्रतः पति सदैव गच्छतां सन्नद्धः कवची खड्गी चापवर्णधरो युव गच्छन् मनोरथस्माकं रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानचरो बलि काकुत्सः पुरुषः पूर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो विघ्नेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामविरधवैर्न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं कर्णार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलां शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणार्यं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम वरदाग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सरसं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य
वामतो जनकात्मज पुरतो मारुतिरस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखं वन्दे वाल्मीकिकोकिलम् आपदामपहर्तरं दातरं सरसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेण विहता निशाचरचमो रामाय तस्मै नमः। रामन्नास्य परायणं परतरं रामस्य दासस्म्यहं रामे चित्तालयः सदा भवतु मे भो राम मामोद्दरः। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशकऋषिविरचितं श्रीरामरक्षस्तोत्रं सम्पूर्णं। श्रीसीतारामचन्द्रार्पणमस्तु।